ॐ श्रीगुरुभ्यो नमः। अस्य श्रीप्रत्यङ्गिरा उग्रकृत्या देवी महामन्त्रस्य प्रत्यङ्गिरा ऋषिः अनुष्टुप् छन्दः। श्रीशक्तिप्रत्यङ्गिरा उग्रकृत्या देवी देवता। ह्रीं बीजं क्रों शक्तिः श्रीं कीलकं मम सर्वशत्रुसंहरणार्थे परमन्त्रपरतन्त्रपरयन्त्रपरकर्म परविद्याभिचारिका नाशनार्थे मम सकुटुम्बस्य सपुत्रकस्य सबान्धवस्य सपरिवारस्य क्षेमस्थैर्य आयुरारोग्य अभिवृद्ध्यर्थे श्रीप्रत्यङ्गिरा महादेवी प्रसादसिद्ध्यर्थे प्रत्यङ्गिरास्तवराजमन्त्रजपे विनियोगः। ध्यानं सहस्रवदनां देवीं शतबाहुं त्रिलोचनां रक्तमाल्याम्बरधरां सर्वाभरणभूषितां शक्तिप्रत्यङ्गिरां ध्यायेत् सर्वकामार्थसिद्धये। नमः प्रत्यङ्गिरां देवीं प्रतिकूलनिवारिणीं मन्त्रसिद्धिं च तां देवीं चिन्तयामि हृदं भजे। प्रत्यङ्गिरां शापहरां भूतप्रेतविनाशिनीं चिन्तयेदुग्रकृत्यां तां परमैश्वर्यदायिनीम्।